त्वा गणपतिगुं हवामहे कविं कवीनां भुवमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतः न शृण्वन्नोतिभिः सेदसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाचिनीवती दीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् ॐ प्रातरग्निं भ्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणः प्रातरश्विनः प्रातर्दितं भूषणं ब्रह्मणस्पतिं प्रातः सोममुतरुद्रगुं हुवेम प्रातर्दितभगमुग्रगुं हुवेम वयं पुत्रमदिधेर्यो विधर्तात् आर्द्रश्चिद्ध्यं मन्यमानस्तुरश्चिद् राजाचिद्ध्यं भगं वक्षेभ्यः भगप्रणेधर्भगः सत्यराजः भगेमान् धियमुदभददन्नः भगप्रणोदनय गोविरश्वैः भगप्ररवर्वन्तः स्यामः उथेधानीं भगवन्तः स्यामः उदप्रविद्धोदमध्ये अन्ना उतोदिधा भगवन् सूर्यश्च वयं देवानागुं शुभतौ श्यामः भग एव भगवागुमस्तु देवाः तेन भयं भगवन्तः स्यामः त्वं त्वा भगः सर्वहिद्यो हवीमि शनो भगपुरयेताववेह शमद्भरा योषशो नमन्था दधिघ्रावे वशुचये फताय अर्वाचीर्णं वसुभिधं वहन्नः रसमिवाश्वा वाजिनः वहन्तुरश्वावतेर्गौमतेर्न उषासः वीरमतेर्सदमुच्छन्तु भद्राः घृतं दुहानागुं विश्वधप्रवीणाः यूयं पादस्वस्त्यभिः सदा नः यो मा आग्नेर्भागिरगुं सन्तमता भागुं शुगीर्षते अभागमग्ने तं कुरु मामग्नेर्भागिनं कुरु योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा भा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वाग्नेरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असो वै तपन्नपामायतनम् आयतनवान् भवति योमुष्यतपतायतनं वेद आयतनवान् भवति आपो वा मुष्यतपतायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमसायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम्
आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसीयसाहिने नमो वयं वैः श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैः श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः हरेण नागं निहितं गुहायां बिभ्राजते तत् यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् सन्न्यासयोगात् यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ते सर्वे दह्रं विभापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसहस्तं तत्रापि दघ्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् ओ वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। स्वस्ति प्रजाभ्यां परिपालयन्त्यां न्यायेन मार्गेण महीं महिषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। गणनायकं गणेश्वरं गणनायकं गणेश्वरं गणनायकं गणेश्वरं गणनायकं गणेश्वरं गौरीतनयं गजाननं गौरीतनयं गणनायकं गणेश्वरं गणनायकं गणेश्वरं मूषिकवाहन हे गणनाथं मूषिकवाहन हे गणनाथं आशाङ्कुशधर बालगजाननम् आशाङ्कुशधर बालगजाननम् आनन्दताण्डव नर्तन गणपतिम् आनन्दताण्डव
విఘ్ననాశకం విఘ్నేశ్వరం వినాయకం విఘ్ననాశకం విఘ్నేశ్వరం వినాయకం విఘ్ననాశకం విఘ్నేశ్వరం గణనాయకం గణేశ్వరం గణనాయకం గణేశ్వరం గౌరీతనయం గజాననం గౌరీతనయం గజాననం గణనాయకం గణేశ్వరం గణనాయకం గణేశ్వరం మూషికవాహన శ్రీగణనాథం మూషికవాహన శ్రీగణనాథం ఆశాంగుశధర బాలగజాననం ఆశాంగుశధర బాలగజాననం ఆనంద తాండవ గణపతి ఆనంద తాండవ రతన గణపతి వినాయకం విఘ్ననాశకం విఘ్నేశ్వరం వినాయకం విఘ్ననాశకం విఘ్నేశ్వరం వినాయకం విఘ్ననాశకం విఘ్నేశ్వరం వినాయకం విఘ్ననాశకం విఘ్నేశ్వరం గణనాయకం గణేశ్వరం
కమలనయనం నారాయణం
నారాయణం సత్యనారాయణ గోవింద మాధవ సాయి నారాయణ సత్యనారాయణ గోవింద మాధవ సాయి నారాయణ గోవింద కేశవ राजा हे साई महाराजा राजा साई महाराजा राजा हे साई महाराजा दिनों के साई
राजा है साई महाराजा फूलों के हाथ साई राम देवा भी देवा है साई महादेवा पुरंदर राम साई राम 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 हरे कृष्ण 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 हरे राम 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 हरे कृष्ण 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 हरे कृष्ण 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 राजाधिराजा हे साई महाराजा जय पांडुरंग प्रभो विठला हे पांडुरंग प्रभो विठला जय पांडुरंग प्रभो विठला जगदोधारा हरि विठला पांडुरंग विठला पंढरीनाथ विठला पांडुरंग विठला पंढरीनाथ विठला जगदोधारा हरि विठला जगदोधारा हरि विठला पांडुरंग प्रभो विठला जगदोधारा हरि विठला विठला पंढरीनाथ विठला हरि विठला शांति समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु समस्त लोका
सुखिनो भवन्तु ओम शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।